षष्ठोऽध्यायः। ध्यानम्। ॐ नागाधीश्वरविष्टरां फलिपनोत्तं सुररत्नावली भास्वरदेहलतां दिवाकरनिभां नेत्रत्रयोपासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वर भैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ नमश्चण्डिकायै। ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतोमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात्। तस्य दूतस्य तद्वाक्यमारण्यसुरार्षतः सक्रोधः प्राह दैत्यानाम् हरिवं धूम्रलोचनम्। हे धूम्रलोचनासु त्वं स्वसैन्यपरिवारितः कामानय बलादुष्टां केशाकर्षणविह्वलां तत्परित्राणतः कच्चित् यदि भोस्तिष्ठते परः स हन्तव्यो मरो वापि यशो गन्धर्व एव वा। ऋषिरुवाच तेन प्रस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतश्चष्टासहस्राणामसुराणां धृतययौ सदृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चैः मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भक्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलां। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलानयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तसोऽभ्यधावत्तामसुरो धूम्रलोचनः ओङ्कारेणैव तं भस्मसाच्चकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तदाम्बिका प्रवर्षसायकैस्तीक्ष्णैस्तदा शैलिपरश्वतैः ततो दुतसकोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहनः काञ्चित्करप्रहारेण दैत्यानासेन चापरान् आक्रम्य चादरेणान्यान् स जगान महासुरान् केषाञ्चित् पाटयामास नखैकोष्ठानि केसरी तदा कलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसा कृतास्तेन तदा परे पपौ च रुधिरकोष्ठादन्येषां दुतकेसरः शरेण तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षैतं कृष्णा देवी केसरिना ततः चुकोपदैत्याधिपतिं शुम्भप्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सासमानीयशालघु केशेष्वाकृष्य बद्ध्वा वा यदि वत्संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्य तां बद्ध्वा गृहीत्वा तदाम्बिका। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये षष्ठः। सर्वं श्री दुर्गा मातृचरणा